ஸ்ரீமதே ராமானுஜாய நமஹ. ஸ்ரீ ஆண்டாள் சுப்ரபாதம். விஷ்ணுசித்த சுதே கோதே பூர்வா சந்தியா பிரவர்த்ததே உத்திஷ்ட ஜகதீஷித்ரி கர்த்தவ்யம் லோகரக்ஷணம். விஷ்ணுசித்த சுதே கோதே பூர்வா சந்தியா பிரவர்த்ததே உத்திஷ்ட ஜகதீஷித்ரி கர்த்தவ்யம் லோகரக்ஷணம். உத்திஷ்டோத்திஷ்ட ஹே கோதே உத்திஷ்ட துளசி சுதே உத்திஷ்ட லோகமாதஸ்த்வம் த்ரைலோக்யம் மங்களம் குரு. மாதः சமஸ்த ஜகதாம் வடவ்ருக்ஷதாமா வக்ஷ பிரதேச சமலங்கரணார்த்தமத்ய त्वन्मौलिगन्ध सुरभीकृत चारुमाला वाचान् हि तिष्ठति तव सुप्रभातम्. तव सुप्रभातमरुणाब्जलोचने भवतु प्रसन्नवदनेन्दुमण्डले गिरिपुत्रिकादिवणिताभिरार्चिते वररङ्गनाथ दयिते दयानिधे. दिग्मांशुणा विकसितानि मनोहराणि पङ्केरुहाणि कुमुदानि निमीलितानि कूजन्ति कोकिलगणाः सुखसारिगात्याः श्रीविष्णुचित्ततनये तव सुप्रभातम्. सद्मन्तरेषु निवसत् व्रजगण्यकाभिः स्वर्णादिभूषितकरै तदिमन्तनोद्धः श्रोत्राश्रयोद्यनतु किं मधुरोरवस्ते श्रीविष्णुचित्ततनये तव सुप्रभातम्. भट्टारकादिमुनयः सपुपास्य सन्ध्याम् क्षीरादिपक्वफलपक्षयकार महान्तः त्वद्देहपोषणरथाः खलु तादवर्गाः तिष्ठन्ति देवि वसुधे तव सुप्रभातम्. वैकानसाख्यवरवंश सुजात विप्राः श्रीमल्लिकादिषु मनोहर पुष्पकाणि आदाय पादयुगमर्चयितुम् प्रपन्नाः श्रीविष्णुचित्ततनये तव सुप्रभातम्. श्रीमत्त्रिवेणिवरतीर्थघटान्वहन्तः त्वन्मज्जनार्थमधुनात्र समागताश्च त्वत्किङ्करा प्रियतमा सुविशुद्धभावाः तिष्ठन्ति देवि वसुधे तव सुप्रभातम्. श्रीधर्मनामकवरात्रिसुरम्यसानौ श्रीचम्बकाख्यवनशोभितदेशमध्ये श्रीधन्विनव्यवरभत्तनवासशीले श्रीविष्णुचित्ततनये तव सुप्रभातम्. श्रीभट्टनाथकृतकृत्रिमकाननेतु श्रीवैजयन्ति तरुमूलसुरम्यदेशे श्रीमत्कुलीरगुजवासरफल्गुनीपे जातासि देवि वरदे तव सुप्रभातम्. पञ्चानना जगजवक्त्रषटाननात्या अत्रागतात्य विभुता दयिता समेताः त्वद्दर्शनोत्सुकतया सुकृताभिलाषाः तिष्ठन्ति देवि वसुधे तव सुप्रभातम्. सूर्येन्दुभौमबुधवाक्पदिसुक्रमन्ता मेषादिराशिपदय सह पत्निवर्गाः श्रीधन्विनव्यनगरम् समुपागतास्तु त्वामाश्रयन्ति वसुधे तव सुप्रभातम्. श्रीवल्लभाग्यवरराज महाधिराज श्रीचोळराज ध्रुवराह खलु केरलाद्याः माणिक्यहेममुकुटा तव पादपद्मम् देव्याश्रयन्ति वसुधे तव सुप्रभातम्. श्रीमद्वनात्रिवरवेङ्कटशैलरङ्ग। श्रीकृष्णपद्दनवरादिनिवासि देवाः त्वन्मङ्गलोक्तिमधुरैरुकृष्टचित्ताः तिष्ठन्ति देवि वसुधे तव सुप्रभातम्। श्रीद्वारकासु मधुरा व्रजपत्तनाथी वृन्थाटवीनि वचनाहरयोऽधुनात्र त्वद्दिव्यसूक्तिमधुरैः परिदुष्टचित्ताः तिष्ठन्ति देवि वसुधे तव सुप्रभातम्। वाचा सुदत्तशुकठा सुधान्नपूर्णः श्रीसुन्दराख्य नृपति स्वतलं विहाय धर्मात्रिचरणुमगमत् तव दर्शनार्थम् श्रीविष्णुचित्ततनये तव सुप्रभातम्। तङ्गाळभूतर निवासि रमानिवासः अत्रागतम् अयमधुना गरुडाधिरूढः त्वदीय वक्त्र शतपत्र विलोकनार्थम् श्रीविष्णुचित्ततनये तव सुप्रभातम्। श्रीवेङ्कटाचल निवासि रमानिवासः त्वद्भुक्तमाल्य सुरभीकृत दिव्यगात्रः श्रीधन्विनव्यनकरोत्तरवर्तमान शैलेषु तिष्ठति धरे तव सुप्रभातम्। इक्ष्वाकुपूजित हरिर्वररङ्गनाथः त्वत्पाणिपीठन् कृते गरुडाधिरूढः अत्रागतोऽयमरविन्द दलाय दाक्षः श्रीविष्णुचित्ततनये तव सुप्रभातम्। इक्ष्वाकुपूजित हरिर्वररङ्गनाथः त्वत्पाणिपीठन् कृते गरुडाधिरूढः अत्रागतोऽयमरविन्द दलाय दाक्षः श्रीविष्णुचित्ततनये तव सुप्रभातम्। ஸ்ரீ ஆண்டாள் திருவடிகளே சரணம். ஸ்ரீமதே ராமானுஜாய நமஹ. கிருஷ்ணார்ப்பணம்.